नमस्कारः स्वागतम् अत्र भवतां सर्वेषाम् अस्मिन् संस्कृतवार्ता प्रसारणे अहमस्मि विभाविष्टः सम्प्रति अद्यतन वार्ताः प्रधानमंत्री पद प्रत्याशी श्री नरेंद्र मोदी ह्य मुरली मनोहर जोशी लालकृष्ण आडवाणी प्रभृतीन् दलस्य वरिष्ठ नेतृन् अमिलत् प्रशासन संरचनातः प्राक् गुजरात भवने भाजपा दलाध्यक्ष राजनाथ सिंह महोदय से आवासे राष्ट्रीय स्वयंसेवक संघस्य स्थानीय कार्यालय केशव कुंजे च राजनीतिक मंत्रणां सुतरां सक्रियत्वेन प्रवर्तिताः एवम् आकल्प्यते यत् प्रशासने संयुति दलान्यपि समावेक्षन्ते। लोकसभा निर्वाचनेषु जनता दल संयुक्तस्य अभद्र प्रदर्शनान्तरं बिहार मुख्यमंत्रिणा श्री नीतीश कुमारेण प्रदत्त त्यागपत्रात् उद्भूतं राजनीतिकं संकटं इदानीमपि प्रवर्तते। यतोहि दलस्य ह्यस्तने उपवेशने नूतनं नेतारं चेतुं साफल्यं नैव अधिगतम्। दलस्य सर्वैरपि नेतृभिः दृढतया प्रतिपादितं यत् श्री नीतीश कुमारः एव मुख्यमंत्री रूपेण कार्यं कुर्यात्, परन्तु श्री कुमारः एतत् कर्तुं न्यषिधत्। विषयेऽस्मिन् अन्तिमं निर्णयं ग्रहीतुं दलस्य विधायकाः अद्य पुनः मिलिष्यन्ति। राष्ट्रपतिः श्री प्रणव मुखर्जी पञ्चदश्याः लोकसभायाः विघटनं गतदिने सद्यः प्रभावात् व्यदधात्। निवर्तमानेन केन्द्रीय मन्त्रिमण्डलेन शनिवासरे स्वीये अन्तिमे समुपवेशने पञ्चदश्याः लोकसभायाः सद्यः प्रभावात् विघटनं समनुशासितम् आसीत्। नूतन लोकसभा संरचनायाः प्राक् एषा खलु आवश्यकी औपचारिकता भवति। इतः पूर्वं निर्वाचनायोगः राष्ट्रपतिं प्रणव मुखर्जी महोदयं सम्मिल्य लोकसभायाः नवनिर्वाचितानि त्रिचत्वारिंशत् उत्तर पञ्चशत सांसदानां सूचीं तस्मै अर्पयत्। प्रमुख निर्वाचन आयुक्त श्री वी एस संपत महोदयः अपराभ्याम्, निर्वाचन आयुक्ताभ्याम् एच एस ब्रह्मा, नसीम जैदी महोदयाभ्याम् सह सम्भूय राष्ट्रपतये नवनिर्वाचित सांसदानां सूचीं समर्पितवान्। अनेन साकमेव नूतन प्रशासन संरचनायाः प्रक्रियाम् आरब्धुं राष्ट्रपतिः प्रभविष्यति। लोकसभा निर्वाचनेषु प्रचण्डतम पराजयानन्तरं कांग्रेस दलस्य कार्यसमितिः अद्य नवदिल्ल्यां सम्मेलिष्यति। मेलनस्य अध्यक्षं दलाध्यक्षया सोनिया गांधी महाभाग्या विधास्यते। निर्वाचनेषु पराजयस्य दायित्वं स्वीकृत्वा सोनिया राहुल गांधी महाभाग्यां निगदितम् आसीत् यत् जनादेशः निष्प्रचमेव कांग्रेस दलं विरुद्ध आसीत्। ताभ्याम् एतदपि उदीरितमासीत् यत् कांग्रेस दलेन सुबहु आत्ममन्थनं करणीयम्। आम आदमी पार्टीति दलेन दिल्ल्यां पुनः प्रशासन संरचनाया संभावना निराकृता। कांग्रेस दलेनापि उदीरितं यत् एतद्धि आपदलाय समर्थनापेक्षया नूतनानि निर्वाचनानि समीहते। आपदलेन एकस्मिन् ट्वीट टिप्पणे प्रकाशितं यत् एतद्दलं त्यागपत्रानन्तरम् एव पुनर्निर्वाचनानि आकांक्षते। दलस्य सफलतया समुत्साहितः दिल्ली भाजपा दलाध्यक्ष डॉ. हर्षवर्धन रविवासरे अभाणीत् यत् तदीयं दलं राजधान्यां विधानसभा निर्वाचनार्थं सन्नद्धम् अस्ति। तेन उदीरितं यत् तदीयं दलं दिल्ल्यां प्रशासन संरचनायै नैव चेष्टिष्यते, अपितु बृहत्तरं जनादेशं लप्स्यते। असौ सुस्पष्टं बहुमतं समाप्तुं आत्मविश्वासं प्राकट्यत्। अनेन सहैव सम्पन्नताम् आप्नोति संस्कृतवार्ता प्रसारणमेतत्। श्वनूतनः वार्ता समुपादाय पुनरागमिष्यामः। भवेत् तावत् शुभं मङ्गलम्।